नमस्ते वार्ता संस्कृतं प्रति स्वागतम् इयमत्र रेश्मा अथो प्रमुखाः वार्ताः। सदस्यानाम् असमीचीनव्यवहारः समाचरितः इत्यतः एव निवर्तनमकरोत् इति राज्यसभा अध्यक्षः वेङ्कय्या नायडू महाशयः उक्तवान्। कस्यापि विरोधं नाचरति अध्यक्षः इति च सः उक्तवान्। कालेऽस्मिन् सदस्यानां निवर्तनस्य तथा कृषिबीजकस्य अङ्गीकारे च विरोधं प्रकट्य विपक्षदलानि सभायाः बहिरागमनम् अकुर्वन्। संयुक्त मानवाधिकार सभायाः प्रवर्तनेषु समग्ररीत्या नवीकरणम् अपेक्षते इति प्रधानमन्त्री नरेन्द्र मोदी उक्तवान्। यदि नवीकरणानि न अनुष्ठीयते तर्हि संस्थायाः विश्वासस्य हानिरजायत इति च मोदीवर्यः अब्रवीत्। संयुक्त मानवाधिकार सत्रस्य 75तम वार्षिकसमावेशस्य भगतया समयोजित समावेशे भाषमाणः आसीत् प्रधानमन्त्री। जम्मूकाश्मीरे प्रवृत्ते संग्रामे एकः भीकरः सैन्येन मारितः। बुद्गामस्य चाराचेर शेरिफ क्षेत्रस्य समीपे प्रदेशे संग्रामं प्रवृत्तम्। कालेऽस्मिन् आतङ्कवादव्यवहारविषये NIA प्राधिकरणेन बारामुला क्षेत्रस्य विभिन्नासु प्रविश्यासु संशोधना आरब्धा। भारते कोरोनाबाधितानां संख्या 55 लक्षम् अधिगता। 24 होराभ्यन्तरे 75,000-अधिकेभ्यः रोगबाधा आबाधिता। कालेऽस्मिन् 44 लक्षं जनाः रोगविमुक्तिं प्राप्तवन्तः। वार्ताः विस्तरेण। संयुक्त मानवाधिकार सभायाः प्रवर्तनेषु समग्ररीत्या नवीकरणम् अपेक्षते इति प्रधानमन्त्री नरेन्द्र मोदीवर्यः उक्तवान्। यदि नवीकरणानि न अनुष्ठीयते तर्हि संस्थायाः विश्वासस्य हानिरजायत इति च मोदीवर्यः अब्रवीत्। संयुक्त मानवाधिकार सत्रस्य 75तम वार्षिकसमावेशस्य भागतया समायोजिते समावेशे भाषमाणः आसीत् प्रधानमन्त्री। वैश्विकस्तरे अधुना अनुवर्तित प्रतिसन्धीन् अभिमुखीकर्तुं संयुक्त मानवाधिकार सभया नूतन नियमानामेवं बान्धवता च आविष्करणीयमिति भारतेन सूचितम्। संयुक्त मानवाधिकार सभायाः 75तम वार्षिकसमावेशस्य भागतया प्रवृत्ते मेलने भाषमाणः आसीत् प्रधानमन्त्री। 75 years ago, a new hope arose from the horrors of war. India was part of that noble vision. It reflected India's own philosophy of Vasudhaiv Kutumbakam, which sees all creation as a family. While much has been achieved, the original mission remains incomplete. The declaration also acknowledges the need for reform of the United Nations itself. കാലാനുഗുണം സംയുക്ത മാനവാധികാര സഭയാ സ്वीय ചിന്തനം വിശാലരീത്യാ പരിവർത്തനീയം. വിശ്വേഷു വിദ്യമാനേഷു ലഘുരാഷ്ട്രേഷുപി സമസ്യാः വർത്തन्ते അധുനാ. പുരാതനേ ദൃശികാः एवं നിയമാः ഉപയുജ്യ सम्प्रति विद्यमान പ്രതിസന്ധീൻ പരിഹർത്തും ന ശക്യത്തെ. ശാന്തിപാലനായ വസുദൈവ കുടുംബകമിതി ഭാരതസ്യ തത്വം സർവേ അവലംബനീയ ഇത്യപി നരേന്ദ്രമോദി വർയേണ അവോചത്. We cannot fight today's challenges with outdated structures. Without comprehensive reforms, the UN faces a crisis of confidence. For today's interconnected world, we need a reformed multilateralism. India looks forward to working with all other nations toward this end. ഗത 6 സംവത്സരേഷു വൈശ്വികശാന്തിം പാലയിതും സംയുക്ത മാനവാധികാര സഭായാः വിഭിന്നസേനാ പ്രതി 1,200,000 സൈനികാൻ ഭാരതേന പ്രേഷിതവന്തः. आहत्य प्रवृत्ते 170 शान्तिसैनिक विन्यास कार्यक्रमेषु 50 वारमपि भारतसैनिकाः भागम् अगृह्णन् इत्यपि नरेन्द्रमोदी वर्येण भणितम्। वार्तादलं जनम्। सदस्याः असमीचीनव्यवहारः समाचरितः इत्यतः एव निवर्तनमकरोत् इति राज्यसभा अध्यक्षः वेङ्कय्या नायडू महाशयः उक्तवान्। कस्यापि विरोधं नाचरति इति च सः उक्तवान्। कालेऽस्मिन् सदस्यानां निवर्तनस्य तथा कृषिबीजकस्य अङ्गीकारे च विरोधं प्रकट्य विपक्षदलानि सभायाः बहिर्गमनमकुर्वन्। अस्य समावेशकालं यावत् सभापरित्यागः करणीयः इत्यस्ति निर्णयः। विपक्षसदस्याः क्षमां याचयेयुः इति पार्लमेण्टरी कार्यमन्त्री प्रह्लाद जोशी वर्यः उक्तवान्। अपेक्षितश्चेत् चर्चायै सिद्धो भवामि इति च सः अवोचत्। सभासत्रस्य सुसञ्चालनमालक्ष्य राज्यसभा उपाध्यक्षः श्वः उपवासं करिष्यति। Please go to your seat. I will allow division. They have not gone. Democracy means debate, discussion, decision, not disruption. I has carried an interview of all the 8 members who have been suspended. They all justified it. Not only justified, they said what is wrong in that.
and also confirmed that they have done it. And people, if they don't realize what they have done is wrong, and if they justify, then I leave it to their wisdom, and I leave it to the wisdom of the people who are saying, no, ho gaya. And I once again appeal to all the parties. सीमाप्रदेशात् पूर्णतया सेनाविभागानां प्रत्यानयनं करणीयमिति भारतेन चीनाराष्ट्राय सूचितम्। पाङ्गोङ्ग् चुशुल् प्रविश्यासु पूर्वतनस्थितिः अवलम्बनीया इति सैनिकस्तरसमावेशे भारतेन सूचितम्। नियन्त्रणरेखायाः पार्श्ववर्ती स्थाने मोल्डोयां गतदिने प्रवृत्ते भारत-चीना कमाण्डर् तलचर्चायां किमपि निर्णयं न स्वीकृतम्। परन्तु सीमावर्ती प्रदेशेषु विद्यमानसमस्यायाः परिहारार्थं चर्चा अनुवर्तितुमेव निर्णयम्। गतदिने प्रातःकाले 10:00 आरब्धचर्चा 13 होरापर्यन्तं प्रवृत्ता इति सैनिकवृत्तान्तैः संसूचितम्। चुशु पाङ्गोङ्ग् स्थानाभ्यां चीना सैनिकाः प्रतिनिवर्तनं करणीयमिति निर्णये भवति भारतमधुना। चीनाराष्ट्रं भारतस्य अवश्यमिदं निराकृतम् इत्यतः चर्चायां किमपि निर्णयं न प्रवृत्तम्। भारतमपि सैनिकानां प्रतिनिवर्तनं करणीयमिति चीनाराष्ट्रमपि अवश्यमुन्नीता आसीत्। परन्तु चीनायाः प्रतिनिवर्तनं विना किमपि न करिष्यति इति भारतेन स्वीयमनोगतं प्रकटितम्। लडाख् स्थानस्य उन्नतप्रविश्यासु भारतेन सेनाविन्यासं सुदृढम् अकरोत्। तथा नियन्त्रणरेखायाः पार्श्ववर्ती स्थानेषु वायुसेनायाः युद्धविमानानां सज्जीकरणमपि कृतम्। वार्तादलं जनम्। जम्मूकश्मीरे प्रवृत्ते संग्रामे एकः भीकरः सैन्येन मारितः। बुद्गामस्य चरेरा शरीफ क्षेत्रस्य समीपप्रदेशे संग्रामः प्रवृत्तः। कालेऽस्मिन् आतङ्कवादव्यवहारविषये राष्ट्रीय अन्वेषण अभिकरणेन बारामुळा क्षेत्रस्य विभिन्नासु प्रविश्यासु संशोधना आरब्धा। जम्मूकाश्मीरस्य बुद्गाम जनपदे भारतसेना आतङ्कानुचरयोः मितः सम्प्रहरं प्रवृत्तम्। सम्प्रहरे अस्मिन् आतङ्कानुचरं रक्षासेनया मारितम्। आतङ्कानुचरान् अभिज्ञातुं यत्नः अधुना अनुवर्तते। एतस्य सकाशात् भूषुण्डयः संगृहीताः। च्रारै शरीफ प्रविश्यायां गतदिनरात्रौ आसीत् सम्प्रहरमिदं प्रवृत्तम्। प्रदेशे अस्मिन् आतङ्कानुचराः गुप्तवासं कुर्वन्ति इति गूढसन्देशस्य अधिष्ठाने आरक्षकाः CRPF सेनाभटाः च संयुक्ततया आचरिते समवेक्षणे काले आसीत् सम्प्रहरं प्रवृत्तम्। समवेक्षणवेलायां रक्षाभटाः आतङ्कानुचरान् शरणगतिमाचरितुम् अवश्यमुन्नीता। परन्तु आतङ्कानुचराः आक्रमणमारब्धम्। आक्रमणे अस्मिन् एकः CRPF बलभटाय परीक्षितिरवाप्तम्। एतस्य स्वास्थ्यस्थितौ आशङ्का न आवश्यकी तथा सम्प्रहरमिदं प्रवृत्तप्रदेशं सम्पूर्णतया सैनिकानां नियन्त्रणे विद्यन्ते इति सेनाप्राधिकरणेन सूचितम्। वार्तादलं जनम्। पश्चिमबङ्गराज्ये आतङ्कसम्बद्धमाचर्यमाना अनेके भवन्ति इति NIA प्राधिकरणेन सूचितम्। इतरौ द्वौ अभिज्ञातौ। उभयोः आसेदबन्धनाय यत्नः प्रचलति इति च NIA प्राधिकरणम् अवक्तयत्। गतदिने मुर्शिदाबाद स्थानात् अभिज्ञातस्य सकाशात् प्राप्त सूचनानुसारं भवति अन्वेषणम्। एषु द्वौ छात्रौ स्तः। महाराष्ट्रराज्ये भूकम्पः प्रवृत्तः। रिक्टर् मापने 3.5 तीव्रता अङ्किता। अद्य प्रातः 3 पाल्घारस्य समीपे आसीत् भूकम्पः। मानवहानिः न आवेदिता। भारते कोरोनाबाधितानां संख्या 55 लक्षम् अधिगता। 24 होराभ्यन्तरे 75,000 रोगबाधा आबाधिता। कालेऽस्मिन् 44 लक्षं जनाः रोगविमुक्तिं प्राप्तवन्तः। संहत्य शेषे राष्ट्रे 35,980,000 मृताः अभवन्। भारते कोरोना अणुबाधितानां संख्यायां वर्धना अंकिता। आहत्य रोगग्रस्तानां संख्या 55 लक्षम् अधिगता। गत 24 होराभ्यन्तरे काले 75,000 नूतनया अणुबाधा प्रतिवेदिता। समये मृत्युमुपगतानां संख्या अपि प्रवर्धते। गतदिने अणुबाधया अनया सहस्राधिकं जनाः दिवङ्गताः अभवन्। अनेन मृत्युमुपगतानां संख्या 88,000 प्राप्तम्। कालेऽस्मिन् रुग्णानां संख्यायां जायमानवर्धनाविषये आशङ्का न आवश्यकी इति सूचयति केन्द्र स्वास्थ्य विभागः। इतरराष्ट्राणि अपेक्षया अधिकाः कोरोना परिशोधना भारते वर्तन्ते। हेतुना अनया एव रुग्णानां संख्या प्रवर्धते इत्यपि स्वास्थ्य विभागेन सूचितम्। राष्ट्रस्य रोगमुक्त्यर्थे प्रतिदिनं वर्धना जायते। सम्प्रति भारतस्य रोगविमुक्त्यर्कः 80.68% इति अङ्कितम्। गत 24 होराभ्यन्तरे 33,900,000 कोरोना परिशोधना अकुर्वन्। वार्तादलं जनम्। अस्येषे विश्वे कोरोना अणुसङ्क्रमणेन मृत्युमुपगतानां संख्या 10 लक्षं प्रति। एतावत् 69,900,000 जनाः अणुसङ्क्रमणेन अनेन मृताः अभवन्। तथा च 9,77,400,000 जनाः रोगग्रस्ताः अभवन्।
अधिकाः अणुबाधिताः अमेरिकाराष्ट्रे भवन्ति। ब्रिटन् राष्ट्रे गृहनिरीक्षणस्य उल्लङ्घनमाचरितेभ्यः सकाशात् 5,9 लक्षं रूप्यकाणि स्वीकर्तुं सर्वकारेण विज्ञप्तिम् अकरोत्। कोरोनाबाधितैः सह सम्पर्कमाचरितश्चेत् स्वयं निरीक्षणे भूयात्। अस्य उल्लङ्घनं क्रियते तर्हि 10,000 पौण्ड् दण्डशुल्कं स्वीकरिष्यति इति ब्रिटिश् प्रधानमन्त्री बोरिस् जोन्सनः सूचितवान्। अमेरिका राष्ट्रपति डोनाल्ड ट्रम्प् वर्याय विषपत्रलेखनं कृतां वनितां केनडा सीमाप्रदेशात् आरक्षकाः आसेदम् अकरोत्। रसिन् धूळिः प्रसारितं पत्रं टेक्सास् आरक्षकालयं प्रति च इयं प्रेषितवती। 14-2000 भूतपूर्वराष्ट्रपति बराक् ओबामा वर्येण च निसिन् धूळि प्रसारितपत्रं प्राप्तमासीत्। एर्णाकुलं स्थाने आसेदबद्धः IS अल् ख्वैदा भीकराणां लक्ष्यं IED विस्फोटनानि आसीत्। अनेक लघुविस्फोटनानि कृत्वा परीक्षणम् अकुर्वन्। विदेशराज्येषु प्रवृत्तस्य विस्फोटनस्य दृश्यानि च एते दृष्टवन्तः। विषयेऽस्मिन् NIA प्राधिकरणेन अन्वेषणम् आरब्धम्। काश्मीरातङ्कानुचराः तथा कम्युनिस्ट् आतङ्कवादः च सैनिककेन्द्रादि विभिन्नस्थानेषु आचरितविस्फोटनानि IED इति अग्न्यस्त्रमुपयुज्य आसन्। केरलेषु IS अल् ख्वैदा आतङ्कानुचराः IED अग्न्यस्त्राणां परीक्षणानि एवं लघुविस्फोटनानि च कृतवन्तः इति केन्द्रीय समाचारविभागाय प्रमाणांशाः प्राप्तम्। कोच्चिस्थानात् बद्धभूत अल् ख्वैदा संघाधीशः मुर्शिद् हसनः स्वीय अङ्गसङ्गणकमुपयुज्य विभिन्नराष्ट्रेषु प्रवृत्ते अग्न्यस्त्रविस्फोटनानां दृश्याणि निरीक्षयत्। विस्फोटकवस्तूनि उपयुज्य वेहिकल् बोर्न् इम्प्रवैस्ड् एक्स्प्लोसिव् डिवैस् निर्मातुं पद्धतयः तैः आविष्कृतम्। वङ्गराष्ट्र आतङ्कानुचरैः साकं केरले विद्यमान आतङ्कवादसङ्घः च एतेभ्यः अवष्टम्बं प्रददाति। कोळिकोड जनपदे नादापुरं प्रविश्यायां षड्वारं IED विभागान्तर्भूतः विस्फोटकवस्तूनि परिजानीता आसीत्। NIA प्राधिकरणेन आसेदबन्धनं कृत मुर्शिद् हसनः, याकूब् विश्वासः, मशरफ् हसनः तथा नैके अपि अल् ख्वैदा संघस्य भागतया केरले विद्यन्ते इत्यस्ति सूच्यांशः। वार्तादलं जनम्। वार्ता संस्कृतमत्र सम्बद्धते। सम्प्रति कलयोरकाഴ്ചകൾ पश्यामः। शुभं भूयात्।